ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मुख्यमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराण चतुर्थस्कन्ध अथ एकोनविंशोऽध्यायः। महाराज पृथुंकर 100 अश्वमेध यज्ञ। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। मैत्रेय उवाच अथादीक्षत राजा तु हयमेधसतेन स ब्रह्मावर्ते मनोक्षेत्रे यत्र प्राची सरस्वती तदभिप्रेत्य भगवान् कर्माति स्वयमात्मनः शतक्रतुर्नवमृषे पृथुर्यज्ञमहोत्सवम् यत्र यज्ञपति साक्षात् भगवान् हरिरीश्वरः अन्नो भूयत सर्वात्मा सर्वलोकगुरुः प्रभुः अन्वितो ब्रह्म सर्वाभ्यां लोकपालैः सहानुगैः उपगीयमानो गन्धर्वैः मुनिभिश्चाप्सरो गणैः सिद्धा विद्याधरा दैत्या दानवा गुह्यकादयः सुनन्द नन्दप्रमुखा पार्षद प्रवरा हरेः। कपिलो नारदो दत्तो योगेशाः सनकादयो तमन्नुयुर्भागवता ये च तत् सेवनोत्सुकाः। यत्र धर्मदुघा भूमिः सर्वकामदुघा सती दोग्धि स्माभीप्सितानर्थान् यजमानश्च भारत। उहू सर्वरसान्यद्यः क्षीरदध्यन्नगोरसान् तरवो भूरिवर्ष्माणः प्राशुयन्त मधुच्युतः सिन्धवो रत्ननिकरान् गिरयुन्नं चतुर्विधम् उपायनम् उपाजघ्रू सर्वे लोका सपालकाः इति चाधोक्यदेशस्य पृथस्तु परमोदयम् असूयन् भगवानिन्द्रः प्रतिघातम् अतिकरत्। चरमेणाश्वमेधेन यजमाने यजुप्सितं वन्ये यज्ञपशुं स्पर्धन् अपोवाह तिरोहितः तमत्रीर्भगवान्यक्ष तत्त्वरमाणं विहाय सा आमुक्तम् इव पाखण्डं यो धर्मे धर्मविभ्रमः
अत्रिणा चोदितो हन्तुं पृथुपुत्रो महारथ अन्नो धावत संक्रुद्धः तिष्ठ तिष्ठेति जाब्रवीत् तं तादृशा कृतिं वीक्ष्य मेने धर्मं शरीरिणं जटिलं भस्मनाच्छन्नं तस्मै बाणं न मुञ्चति बद्धा निवृत्तं भूयो हन्त्यवेत्रीरचोदयत् जहि यज्ञहनं तात महेन्द्रं विबुधादमम् एवं वन्यसुतः प्रोक्तः स्तरमाणं विहाय सा अन्वद्रवदभिक्रुद्धो रावणं रुद्रराडिव स्वस्वं रूपं च तद्धृत्वा तस्मान्तर्हितः स्वराट् वीरः स्वपशुमादाय पितुर्यज्ञम् उपेयवान् तत्तस्य चाद्भुतं कर्म विचक्ष्य परमर्षयः नामधेयं ददुस्तस्मै विजितास्व इति प्रभो उपसृज्य तमस्त्रित्वं जहारास्त्वं पुनर्हरि चषाळद्युपतश्चन्नो हिरण्यरसनं विभुः अत्रि सन्दर्शयामास तुरमाणं विहाय सा कपालखट्वाङ्गधरं वीरो नयनम् अबाधतः अत्रिणा चोदितस्तस्मै सन्दधे विशिखं वृषा सो अश्वं रूपं च तद्धृत्वा तस्थावन्तर्हितः स्वराट् वीरश्चाश्वमुपादाय पितृयज्ञमथाव्रजत् ततबद्यं हरेरूपं जगृहुर्ज्ञानदुर्बलः जाने रूपाणि जगृहे इन्द्रो हयोजिहीर्षया तानि पापस्य खण्डानि लिङ्गं खण्डं विहोच्यते एवं इन्द्रे हरत्यस्त्वं वैनयज्ञजिघांसया तद्गृहीतविसृष्टेषु पाखण्डेषु मतिर्नृणां धर्म इत्युपधर्मेषु नग्नरक्तपटादिषु प्रायेण सज्जते भ्रान्त्या तेषळेषु च वाग्मिषु तत् अभिज्ञाय भगवान् पृथुः पराक्रमः इन्द्राय कुपितो बाणम् आदत्तो जत्तकार्मुकः तं मृत्युञ्जयः शक्रवधाभिसन्धितं विचक्ष्य दुष्प्रेक्ष्य मसह्यरं शशं निवारयामासुरहो महामते न युज्यते त्राणबद्धः प्रचोदितात् वयं मरुत्वन्तं विहार्थनाशनं वयामहे तस्रवसाः तत्विषम् अजातजामोपहवैरनन्तरं प्रसह्य राजन् जुहवामते हितम् इति आमन्त्र्य क्रतुपतिं विजुराश्वर्तिजोरुषा श्रुग्धस्तार्जुनहितो वेद्य स्वयंभू प्रत्यसेदत न बध्यो भवताम् इन्द्रो यज्जज्ञो भगवतनु जङ्जिङ्घासद यज्ञेन यस्यष्टास्तनवः सुराः तदिदं पश्यतं महद्धर्मव्यतिकरं द्विजा इन्द्रेणानुष्ठितं राज्ञ कर्मैतद्विजिघांसता पृथुकीर्ते पृथुर्भूयात् हरेको न शतक्रतु अलं ते क्रतुः स्पृष्टि भवान् मोक्षो धर्मवेत् नैवात्मने महेन्द्राय रोषमाहर्तुमर्हसि उद्भावपि हि भद्रं ते उत्तमश्लोकविग्रहो मास्मिन् महाराज कृथा स्वचिन्तं निशामयास्मत् बचादृतात्मा जध्यायतो दैवहतं नु कर्तृं मनोतिरुष्टं विशते तमन्धम् क्रतुर्वीरं मतावेश देवेषु दुर्लभग्रह धर्म व्यतिकरो यत्र पाखण्डैरिन्द्रनिर्मितैः एभिरिन्द्रोपसंसृष्टैः पाखण्डैर्हारिभिर्जनं ह्रियमाणं विचक्षैनं जस्ते यज्ञध्रुवस्तमोत् भवान् परित्रातुमिहावतार्नो धर्मं जनानां समयानुरूपं वेनापचारात् अवलुप्तमद्य तद्देहतो विष्णु कलाशिवन्य
सत्वं विमृश्यास्य भवं प्रजापते संकल्पनं विश्वसृजां पिपीप्रुहि ऐन्द्रीं च मायाम् उपधर्ममातरं प्रचण्डपाखण्डपथं प्रभोजहि। मैत्रेय उवाच इत्थं स लोकगुरुणा समादिष्टो विशाम्पति तथा च कृत्वा वात्सल्यं मघोनापि च सन्धते। कृता बभृत्थ स्नानाय पृथवे भूरिकर्मणे वरान् ददुस्ते वरदा ये तद्बर्हिषि तर्पिताः। विप्राः सत्याशिषस्तुष्टाः श्रद्धया लब्धदक्षिणा आशिषो जुजुजुह्यत्र आदिराजाय सत्कृतः। त्वया हूता महाबाहो सर्व एव समागतः पूजिता दानवानाभ्यां पितृदेवर्षिमानवः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुविजये एकोनविंशोऽध्यायः। भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धं अशुद्धं वा मम दोषः न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।